अथ जनमङ्गलस्तोत्रम्। हरिः ओम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तौघैः सिताम्बरधराय च नाम्नामष्टोत्तरशतम् चतुर्वर्गमभीप्सताम् सद्यः फलप्रदम् नॄणाम् तस्य वक्ष्यामि सत्पतेः। अस्य श्रीजनमङ्गलाख्यस्य श्रीहरयष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य शतानन्द ऋषिः अनुष्टुप्छन्दः धर्मनन्दन श्रीहरिर्देवता धार्मिक इति बीजम् बृहद्वदधर इति शक्तिः भक्तिनन्दन इति कीलकम् चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् वर्णिवे शर्मणीय दर्शनम् मन्दहासरुचिराननाम्बुजम् पूजित